श्रीमन्नारायणीयम् दशकम् 26। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायाम् अग्नधीरालुलोके नैवागस्त्यम् प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः सम्भृतः क्रोधभारः स्तब्धात्मा त्वम् हस्तिभूयम् भजेति शक्त्वाथैनम् प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वम् त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैलेयोथपोऽयम् वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानाम् कुत्र नोत्कर्षलाभः। स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयम् खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्याम् यूथैः सार्धम् त्वत्प्रणोभिरेमे। हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनम् हस्तिनम् पाददेशे शान्त्यर्थम् हि श्रान्तिदोषि स्वकानाम्। त्वत्सेवाया वैभवादुर्निरोधम् युध्यन्तम् तम् वत्सराणाम् सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तम् हस्तिवर्यम् व्यधास्तम्। आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तम् निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठम् सोन्वगादित्परात्मन् श्रुत्वा स्तोत्रम् निर्गुणस्थम् समस्तम् ब्रह्मेशाद्येनाहमित्यप्रयाते सर्वात्मा त्वम् भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात्। हस्तीन्द्रम् तम् हस्तपद्मेन धृत्वा चक्रेण त्वम् नक्रवर्यम् व्यदारीः गन्धर्वेऽस्मिन्मुक्तशापे सहस्ती त्वत्सारूप्यम् प्राप्य देदीप्यते स्म। एतद्वृत्तम् त्वाम् च माम् च प्रगेयो गायेत्सोऽयम् भूयसे श्रेयसे स्यात् इत्युक्त्वैनम् तेन सार्धम् गतस्त्वम् धिष्ण्यम् विष्णो पाहि वातालयेश। श्रीहरये नमः।